प्रज्वलितं वन्दे जातवेदं हुताशनं हिरण्यवर्णम् अनलं समृद्धं विश्वतोमुखम् अग्नेर्दक्षिणतो ब्रह्मा स नमस्तरणं तत्र ब्रह्मोपवेशनम् अस्मिन् बुध बृहस्पति वैधृतिशान्त्याख्ये कर्मणि अहं ब्रह्मा भवामि उत्तरतः प्रणितासनां प्रणिता प्रणयनां वारणमुदकेन सम्पूर्य भूमौ निधाय आलभ्य प्रणयोत्तरतोऽग्ने स्थापनं वरैषाः प्रदक्षिणमगणेः परिस्तरणाम् पुरस्तात् दक्षिणतः पश्चात् उत्तरतश्च इथरता वृत्तिः अर्थवत् पात्रासादनाम् पवित्रच्छेदना दर्भास्त्रयः पवित्रे द्वे प्रोक्षणिपात्रम् आज्यस्थाली चरुस्थाली सम्मार्गकुशाः पञ्च उपयमनकुशाः सप्त समेधस्तिस्रः श्रुवौ आज्यं तिल तण्डुलाः पूर्णपात्रम् पवित्रच्छेदनैः पवित्रीकरणं द्वयोः उपरि त्रीणि निधाय द्वयोर्मूलेन प्रदक्षिणीकृत्य एकीकृत्य छेदयेत् तान् उत्तरतः क्षिपेत प्रोक्षणिपात्रे प्रणितोदकमासिच्य प्रथमः द्वितीयः तृतीयः चतुर्थः पवित्राभ्याम् उत्पवनं प्रोक्षणीनां सव्यहस्तकरणां दक्षिणेनोद्दिङ्गनं ताभिस्तासां प्रोक्षणम् आज्यस्थाल्याः प्रोक्षणं चरुस्थाल्याः प्रोक्षणं सम्मार्गकुशानां प्रोक्षणम् उपयमनकुशानां प्रोक्षणं समिधां प्रोक्षणं सुरुक्स्रुवस्य प्रोक्षणं तिलतण्डुलाः पूर्णपात्रस्य प्रोक्षणम् असञ्चरे प्रोक्षणेर्निधाय आज्यस्थाल्याम् आज्यनिर्वापः दक्षिणत आज्याधिश्रयणम् चरोरधिश्रयणम् आज्यसयोत्तरतः ज्वलदुल्मुखेन पर्यगणीकरणम् इथरता वृत्तिः श्रुवस्य प्रतपनं श्रुवौ प्रतपनं सम्मार्गकुशैः सम्मार्जनम् अगरैः अगरपर्यन्तं मूलैः मूलपर्यन्तं प्रणितोदकेन अभ्युक्षणं पुनः प्रतपनम् शुचः प्रतपनम् सम्मार्जनम् अगरैः अगरपर्यन्तं मूलैः मूलपर्यन्तं प्रणितोदकेन अभ्युक्षणं पुनः प्रतपनम् देशे निधाय सम्मार्गकुशान् अगनौ प्राशय आज्योदवासनं चरोरुद्वासनं
पवित्रेण आज्योत्पवनम् आज्य अवेक्षणम् अपद्रव्यनिरसनम् प्रोक्षणीयाः प्रत्युत्पवनम् तिष्ठन् समिदोऽभ्यादाय प्रोक्षण्यविशेषेण सपवित्रहस्तेनागने प्रदक्षिणमगणीं पर्युक्ष ईशानकोणात्मारभ्य ईशानकोणपर्यन्तं पवित्रयोः प्रणीतासु निदाना दक्षिणाञ्जानवाच्य जुहोति तत्र आघारावाच्यभागौ श्रुवेन होमः मनसः स्वाहा इदं न मम ॐ इन्द्राय स्वाहा इदमिन्द्राय न मम ॐ अग्नये स्वाहा इदमग्नये न मम ॐ सोमाय स्वाहा इदं सोमाय न मम जलमादाय इमानि समिच्चरुतिलाज्यादि अवनीयद्रव्याणि या यक्षमानदेवताः ताभ्यः मया परित्यक्तं न मम यथा दैवतमस्तु।